अभिवादये अहमस्मि सत्यप्रिया अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः संयुक्त राष्ट्रस्य महासभायां स्वीय संबोधने विदेशमंत्री सुषमा स्वराजेन पाकिस्तानीय कुकृत्यं विश्वसमुदाय समक्षं समुद्घाट्य जम्मू कश्मीर राज्यं भारतस्याभिनांगत्वेन पुनरपि प्रतिपादितम् तया स्वीय संबोधने पाकिस्तान प्रधानमन्त्रिणः नवाज शरीफस्य मिथ्या आरोपाः अपि खण्डिताः तत्र च सुषमा स्वराजेन प्रोक्तं यत् उभयपक्षीय वार्तायै न भारतेन कश्चित् उपबन्धः प्रकल्पितः परं वर्षद्वयमध्ये मैत्रीं विहाय उरी पठानकोट बहादुरली सम्बद्ध कुकृत्यदंशोदवहनेनैव भारतं पीडितं सहैव तया बलूचिस्तानस्य संघर्षम् उद्दिश्य भारतीय समर्थनम् अपि समुद्घोषितम् सिन्धुजलसम्पृक्तं सन्धिमुद्दिश्य प्रधानमन्त्रिणा नरेन्द्रमोदिना अधिकारिभिः सह विमृष्टम् विमर्शनात् पश्चात् न सहैव रक्तं जलञ्च कथमपि वहनीयं न चातङ्कस्य परिदृश्ये जलसन्धिसमुपवेशनं स्यात् इत्युद्घोषणं विधाय प्रधानमन्त्रिणा सिन्धुनदीजलस्य प्रभूतोपयोगाय भारतीयाधिकृतिः परिपुष्टा प्रधानमन्त्रिणा मोदिना वैज्ञानिकौद्योगिकानुसन्धानपरिषदः हीरकोत्तरजयन्ती समारोहः समुद्घाटितः तेन परिषद् इयं सर्वविदोद्योगकार्याजातम् इतोपि सरलीकर्तुम् अध्यर्थिताः प्रधानमन्त्रिणा पादपानां सप्तप्रकाराः दृश्यश्रव्यतन्त्रात्मकसमुपवेशनद्वारा कृषकेभ्यः उपायनीकृताः संयुक्तराज्यामेरिकायां राष्ट्रपतिपदप्रत्याशिनोः हिलरी क्लिण्टन् डोनाल्ड् ट्रम्प् इत्यनयोः प्रथमम् अभिभाषणम् आरब्धम् न्यूयॉर्कनगरस्थ होफस्ट्रा विश्वविद्यालयीय प्रांगणे जायमानस्यास्य विशिष्टभाषणावसरस्य साक्षीभूतो वैश्विकसमुदायः सम्प्रति द्रुतवार्ताः बलूचनेता ब्रह्मदाग भुगुतिः संयुक्तराष्ट्रस्य महासभायां विदेशमन्त्री सुषमा स्वराजस्य बलूचिस्तानसम्बद्धवक्तव्यं प्राशंसीत् असौ सम्भावितवान् यदैवं समर्थनम् अग्रेऽपि वर्तेत सूचना प्रसारण राज्यमंत्री राज्यवर्धन सिंह राठौड़ विदेशमंत्री प्रदत्त भाषण प्रशंसितवान् असौ न्यगादीत् यत् भारतेन स्पष्टीकृतं यत् पाकिस्तानं द्विवास्वप्नं न पश्येत् मानवाधिकारांश्च नोल्लङ्घयेत् भारतीयान्तरिक्षानुसन्धानसङ्घटनेन श्रीहरिकोटातः ध्रुवीयोपग्रह प्रक्षेपणयानद्वारा स्केट्सैट् प्रथमम् इत्युपग्रहः जलवायुमहासागरसम्बद्धसूचनासङ्ग्रहणाय प्रक्षेपितः अन्ये च सप्तोपग्रहाः स्वस्वकक्षासु स्थापिताः राष्ट्रपतिप्रधानमन्त्रिभ्याम् एतदर्थं सङ्घटनमिदं वर्धापितम् आगामि विधानसभा निर्वाचनतः पूर्वम् उत्तरप्रदेशे स्वीय मन्त्रिमण्डलस्यान्तिमविस्तृत्यां मुख्यमन्त्री अखिलेशयादवेन चत्वारो मन्त्रिणः योजिताः अन्येषां च षण्णां राज्यमन्त्रिणां पदोन्नयनं भावितम् गृहमन्त्री राजनाथसिंहः दिल्ल्यां ह्यः सूफी विचारकान् अमीलित् अस्मिन् क्रमे अजमेरशरीफस्य सूफी विचारकेण सैयद् जैनुलाबेदीनेन प्रोक्तं यत् असौ काश्मीरं सम्प्राप्य तत्रत्यान् न्यूनः भारतीयराज्यवैशिष्ट्यं बोधयिष्यति जम्मूकाश्मीरस्य अनन्तनागे केन्द्रीयारक्षितारक्षिबलस्य ऊनविंशीय सैन्यसमूहः ग्रेनेड् विस्फोटेन आक्रान्तः आक्रमणेऽस्मिन् व्रणितानां पञ्चसङ्ख्याकानां सैनिकानां चिकित्सा जायते कोलकातायां विशिष्टकार्यबलेन जमातुल् मुजाहिद्दीन बांग्लादेशस्य षड् आतङ्किनः निगृहीताः संयुक्तायुक्तेन विशालगर्गेण सूचितं यत् सन्दिग्धेषु एषु पञ्च आतङ्किनः वर्धमानविस्फोटारोपिणः वर्तन्ते तेलङ्गानाराज्यस्य मुख्यमन्त्रिणा के चन्द्रशेखर रावेण समुत्पन्न जलविप्लवकारणात् करीमनगर वारङ्गल खम्माम जनपदीयाधिकारिणः सन्नद्धा भवितुं निर्दिष्टाः अवधेयास्पदमिदं यद् अद्यावधि तेलङ्गानाराज्यीयाः एकादश नागरिकाः जलविप्लवेन अमुना कालकवलिताः अन्ताराष्ट्रियपरमाणूर्जाभिकरणस्याध्यक्षेण सूचितं यत् अनाद्यावधि ईरानं पूर्णतः प्रतिबन्धरहितम् इति एतन्मध्ये ईरानाधिकारिभिः संयुक्तराज्य अमेरिका एतदर्थम् आरोपितः कानपुरस्य क्रीडाप्राङ्गणे स्वीय ऐतिहासिकी पञ्चशततमी निकषस्पर्धा न्यूजीलैण्डदलं सप्तनवत्यधिकशतधावनाङ्कैः पराजित्य भारतेन विजिता वार्तासंस्करणमेतत् सम्पद्यते अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्